श्रीगुरुभ्यो नमः। ओम श्रीगुरुभ्यो नमः। उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः। उद्भवः क्षोभणो उद्भवः అక్ష వచ్చినప్పుడు ఆ విసర్గ దగ్గర ఆపాల్సిందే. మిగతా అక్షరాల్లాగా దీన్ని జంప్ చేయడానికి లేదు. అక్ష ఎక్కడ వచ్చినా సరే ఇంకా 2-3 చోట్ల కూడా వస్తుంది. ఉద్భవः క్షోభణో దేవः శ్రీగర్భः పరమేశ్వరः. మహన్యాసంలో కూడా మీకు చెప్పా, మీ మనసు వచ్చు కదా. ఏది ఆశుశిష నో వృషభో న యుద్ధో ఘన ఘన క్షోభణశ్చర్షణీనాం అని చెప్తున్నాం కదండి. అట్లాగే ఇప్పుడు కూడా క్షా దగ్గర విడగొట్టాల్సిందే. ఉద్భవः उद्भवः उद्भवः क्षोभणो उद्भवः क्षोभणो देवः देवस् उद्भवः क्षोभणो देवस् देवः श्रीगर्भः परमेश्वरः। श्रीगर्भः परमेश्वरः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः। करणं कारणं कर्ता करणं कारणं कर्ता विकर्ता गहनो गुहः। विकर्ता गहनो गुहः विकर्ता गहनो गुहः। व्यवसायो व्यवस्थानस् व्यवसायो व्यवस्थानस् व्यवसायो व्यवस्थानस्। संस्थानस्थानदो ध्रुवः संस्थानस्थानदो ध्रुवः संस्थानस्थानदो ध्रुवः। परर्धिः परमस्पष्टस्तुष्ण परर्धिः परमस्पष्टस् परर्धिः परमस्पष्टस् परर्धिः परमस्पष्टस् परर्धिः परर्धिः परमस्पष्टः परर्धिः परमस्पष्टस्। स्तुष्टः पुष्टः सुभेक्षणः. ఇక్కడ మామూలు టాలే ఒత్తుటాలు కాదు. स्तुष्टः पुष्टः सुभेक्षणः तुष्टः पुष्टः सुभेक्षणः स्तुष्टः पुष्टः सुभेक्षणः। रामो विरामो विरतो रामो विरामो विरतो रामो विरामो विरतो। मार्गो नेयो नयो नयः मार्गो नेयो नयो नयः मार्गो नेयो नयो नयः। वीरशक्तिमतां श्रेष्ठो वीरशक्तिमतां श्रेष्ठो वीरशक्तिमतां श्रेष्ठो। धर्मो धर्मविदुत्तमः धर्मो धर्मविदुत्तमः धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः वैकुण्ठः पुरुषः प्राणः वैकुण्ठः पुरुषः प्राणः। प्राणदः प्रणवः पृथुः प्राणदः प्रणवः प्राणदः प्राणदः प्रणवः पृथुः प्राणदः प्रणवः पृथुः पृथुः पृथुः। वैकुण्ठः पुरुषः प्राणः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः। हिरण्यगर्भः शत्रुघ्नो हिरण्यगर्भः शत्रुघ्नो हिरण्यगर्भः शत्रुघ्नो। व्याप्तो वायुरथोक्षजः व्याप्तो वायुरथोक्षजः रथो गदु रथो रथोक्षजः व्याप्तो वायुरथोक्षजः व्याप्तो वायुरथोक्षजः व्याप्तो वायुरथोक्षजः। अर्धुसुदर्शनः कालः अर्धुसुदर्शनः कालः अर्धुसुदर्शनः कालः। परमेष्ठी परिग्रहः परमेष्ठी परिग्रहः परमेष्ठी परिग्रहः। उग्रः संवत्सरो दक्षो उग्रः संवत्सरो दक्षो उग्रः संवत्सरो दक्षो। विश्रामो विश्वदक्षिणः विश्रामो विश्वदक्षिणः विश्रामो विश्वदक्षिणः। विस्तारस्थावरस्थाणुः विस्तारस्थावरस्थाणुः विस्तारस्थावरस्थाणुः। प्रमाणं बीजमव्ययम् प्रमाणं बीजमव्ययम् प्रमाणं बीजमव्ययम्। अर्थो नर्थो महाकोशो अर्थो नर्थो महाकोशो कोशो महाकोशो अर्थो नर्थो महाकोशो अर्थो नर्थो महाकोशो अर्थो नर्थो महाकोशो अर्थो नर्थो महाकोशो। महाभोगो महाधनः महाभोगो महाधनः महाभोगो महाधनः। अनिर्विण्णस्थविष्ठो भूर्
अनिर्विण्णस्त्वविष्टो भूः स्थविष्ठो भूर् अनिर्विण्णस्त्वविष्टो भूर् अनिर्विण्णस्त्वविष्ठविष्ठोर्भूर् अनिर्विण्णस्थविष्टो भूर् अनिर्विण्णस्थविष्टो भूर् धर्मयूपो महामखः धर्मयूपो महामखः धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री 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 क्षमः क्षामः समीहनः क्षमः क्षामः समीहनः क्षमः क्षामः समीहनः यज्ञयुज्यो महेज्यश्च यज्ञयुज्यो महेज्यश्च यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः क्रतुः सत्रं सतां गतिः क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वदर्शी विमुक्तात्मा सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सर्वज्ञो ज्ञानमुत्तमम् सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुव्रतः सुमुखः सूक्ष्मः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् सुघोषः सुखदः सुहृत् सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो मनोहरो जितक्रोधो मनोहरो जितक्रोधो वीरबाहुर्विदारणः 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 स्वापनस्वसो व्यापी स्वापनस्ववसो व्यापी स्वापनस्ववसो व्यापी नैकात्मा नैककर्मकृत् नैकात्मा नैककर्मकृत् नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी वत्सरो वत्सलो वत्सी वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः रत्नगर्भो धनेश्वरः रत्नगर्भो धनेश्वरः 41 ఒకసారి చెప్పును ఉద్భవః క్షోభణో దేవः శ్రీగర్భః పరమేశ్వరः उद्भवः क्षोभणो ఉద్భవః క్షోభణో దేవः उद्भवः क्षोभणो देवस् ఇంకా బాగా ఉద్భవః उद्भवः क्षोभणो देवस् उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः परर्धिः परमस्पष्टः तुष्टः स्पष्टस्तुष्टः परर्धिः परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः रामो विरामो विरतो मार्गो नेयो नयो नयः वीरस्यक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वीरस्यक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः अर्थः सुदर्शनः कालः परमेष्ठी परिग्रहः अर्थः सुदर्शनः कालः परमेष्ठी अर्थः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो महाकोशो महाभोगो महाधनः अर्थो नर्थो महाकोशो महाभोगो महाधनः महाकोशो అంటేనేమో మామూలు వస్తుంది ఇది మెలికి महाकोशो महाभोगो
महाभोगो महाधनः मళ్ళా. अर्थो नर्थो महाकोशो అర్థో నర్థో अर्थो नर्थो महाकोशो महाभोगो महाधनः మిలికి సేపు జాగ్రత్త పడాలి. महाकोशो महाधनः అట్లా పలకాలి. అనిర్విణ్ణస్థవిష్ఠో భూర్ధర్మయూపో మహామఖః अनिर्विण्णस्त्वविष्ठो भूर्धर्म అనిర్విణ్ణస్థవిష్ఠో భూర్ अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः నక్షత్రనేమిర్నక్షత్రీ క్షమః క్షామः సమీహనః नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः నక్షత్రనేమిర్నక్షత్రీ క్షమః క్షామः సమీహనః नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः యజ్ఞయుజ్యో మహేజ్యశ్చ క్రతుః సత్రం సదాంగతిః यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः సర్వదర్శీ విముక్తాత్మా సర్వజ్ఞో జ్ఞానముత్తమం सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् సువ్రతః సుముఖः సూక్ష్మः సుఘోషः సుఖదः సుహృత్ सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् సుఖదः సుహృత్ सुखदः सुहृत् మనోహరోజితక్రోధో వీరబాహుర్విదారణః मनोहरोजितक्रोधो वीरबाहुर्विदारणः స్వాపనస్వవశో వ్యాపీ నైకాత్మా నైకకర్మకృత్ स्वापनस्ववसो व्यापी नैकात्मा नैककर्मकृत् వత్సరో వత్సలో వత్సీ రత్నగర్భో ధనేశ్వరః वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः హరి ఓం हरिः ओम्